Hare Krishna. Today we are going to learn Dhanvantari Mantra, mantra for protection from all diseases. Dhanvantari is incarnation of Mahavishnu himself. Let us start. Om Namo. Om Namo. Om Namo. Bhagavate. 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 Mahasudarshanaya. Mahasudarshanaya. Vasudevaya. Vasudevaya. Dhanvantaraye. Dhanvantaraye. Amrita Kalasha Hastaya. Amrita Kalasha Hastaya. Sarva Bhaya Vinashaya. Sarva Bhaya Vinashaya. Though it is mentioned here Sarva, it is generally, it is pronounced as Sarva. Okay, just telling. Sarva Roga Nivaranaya. Sarva Roga Nivaranaya. Trailokya Pathaye. Trailokya Pathaye. Trailokya Nidhaye. Trailokya Nidhaye. Sri Mahavishnu Swarupa. Sri Mahavishnu Swarupa. Sri Dhanvantari Swarupa. Sri Dhanvantari Swarupa. Ishvara is added here, but we generally say only Dhanvantari Swarupa, which is I am having the traditional one. Shri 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 Aushadha Chakra Aushadha Chakra Narayanaya Swaha Narayanaya Swaha. Now we will add a few syllables together and chant. Om Namo Bhagavate Mahasudarshanaya. Om Namo Bhagavate Mahasudarshanaya. Vasudevaya Dhanvantaraye. Vasudevaya Dhanvantaraye. Amrita Kalashahastaya Sarva Bhaya Vinashaya. Amrita Kalashahastaya Sarva Bhaya Vinashaya. Sarva Roga Nivaranaya. Sarva Roga Nivaranaya. Trailokya Pathaye Trailokya Nidhaye. Trailokya Pathaye Trailokya Nidhaye. Sri Mahavishnu Swarupa Sri Dhanvantari Swarupa. Sri Mahavishnu Swarupa Sri Dhanvantari Swarupa. Shri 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 Aushadha Chakra Narayanaya Swaha. Shri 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 Aushadha Chakra Narayanaya Swaha. Narayana Swaha. Further, we will add a few more syllables. Om Namo Bhagavate Mahasudarshanaya Vasudevaya Dhanvantaraye. Om Namo Bhagavate Mahasudarshanaya Vasudevaya Dhanvantaraye. Amrita Kalashahastaya Sarva Bhaya Vinashaya Sarva Roga Nivaranaya. Amrita Kalashahastaya Sarva Bhaya Nivaranaya. Trailokya Pathaye Trailokya Nidhaye Shri Mahavishnu Swarupa. Trailokya Pathaye Trailokya Nidhaye Shri Mahavishnu Swarupa. Shri Dhanvantari Swarupa Shri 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 Aushadha Chakra Narayanaya Swaha. Shri Dhanvantari Swarupa Shri Aushadha Chakra Narayanaya Swaha. Now four lines together. Om Namo Bhagavate Mahasudarshanaya Vasudevaya Dhanvantaraye. अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। ओम नमो भगवते महासुदर्शनाय निवारणाय त्रैलोक्यपथये त्रैलोक्यनिधये श्री महाविष्णु स्वरूप श्री धन्वंतरी स्वरूप श्री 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 औषध चक्र नारायणाय स्वाहा। औषध चक्र नारायण स्वाहा। Entire shloka. ओम नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय त्रैलोक्यपतये त्रैलोक्यनिधये श्री महाविष्णु स्वरूप श्री धन्वन्तरी स्वरूप श्री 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 औषध चक्र नारायणाय स्वाहा। ओम नमो भगवते वासुदेवाय नारायणाय स्वाहा। इसका ट्रांसलेशन देखेंगे। I bow down and pray to Lord Dhanvantari, who is the incarnation of Lord Vishnu and called as Sudarshana Vasudeva Dhanvantari. You hold in your hands the kalasha filled with the nectar of immortality. O Lord, you can remove all the fears and diseases. You protect all the three worlds and you are the well-wisher of all created beings. You are the Lord of Ayurveda and the manifestation of Lord Vishnu. You are the ultimate healer of all the living beings. We worship you and pray to you. तो अभी हम ट्यून में सीखेंगे, थोड़ी थोड़ी देर सेपरेट करके बाद में जोड़ेंगे। ओम नमो भगवते, ओम नमो भगवते, ओम नमो भगवते, ओम नमो भगवते महासुदर्शनाय, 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 महासुदर्शनाय वासुदेवाय धन्वन्तरये, वासुदेवाय धन्वन्तरये, वासुदेवाय धन्वन्तरये, वासुदेवाय धन्वन्तरये अमृत कलशहस्ताय, अमृत कलशहस्ताय, अमृत कलशहस्ताय, अमृत कलशहस्ताय सर्वभय विनाशाय, सर्वभय विनाशाय, सर्वभय विनाशाय, सर्वभय विनाशाय सर्वरोग निवारणाय, सर्वरोग निवारणाय, सर्वरोग निवारणाय, सर्वरोग निवारणाय। त्रैलोक्यपतये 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 त्रैलोक्यनिधये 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 श्री महाविष्णु स्वरूप विष्णु स्वरूप श्री महाविष्णु स्वरूप श्री महाविष्णु स्वरूप श्री धन्वन्तरी स्वरूप श्री धन्वन्तरी स्वरूप श्री धन्वन्तरी स्वरूप श्री धन्वन्तरी स्वरूप श्री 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 औषध चक्र नारायणाय स्वाहा। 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 पूरा श्लोक में 8 लाइन है, उसमें से 2-2 लाइन अब एक साथ बोले। ओम नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये। ओम नमो भगवते सुदर्शनाय देवाय धन्वन्तराय। ओम नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये। ओम नमो भगवते सुदर्शनाय देवाय धन्वन्तरये। अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। अमृतकलशहस्ताय भयविनाशाय सर्वरोगनिवारणाय। अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। त्रैलोक्यपतये त्रैलोक्यनिधये श्री महाविष्णु स्वरूप। त्रैलोक्यपतये त्रैलोक्यनिधये महाविष्णु स्वरूप। त्रैलोक्यपतये त्रैलोक्यनिधये श्री महाविष्णु स्वरूप। त्रैलोक्यपतये त्रैलोक्यनिधये महाविष्णु स्वरूप। श्री धन्वन्तरी स्वरूप श्री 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 औषध चक्र नारायणाय स्वाहा। श्री धन्वन्तरी स्वरूप श्री औषध चक्र नारायणाय स्वाहा। श्री धन्वन्तरी स्वरूप श्री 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 औषध चक्र नारायणाय स्वाहा। श्री धन्वन्तरी स्वरूप श्री श्री औषध चक्र नारायणाय स्वाहा। 4 lines at a time. ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये सर्वभयविनाशाय सर्वरोगनिवारणाय। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। त्रैलोक्यपतये त्रैलोक्यनिधये श्रीमहाविष्णुस्वरूप श्रीधन्वन्तरी स्वरूप श्री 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 औषधचक्रनारायणाय स्वाहा। श्री श्री औषधचक्रनारायणाय स्वाहा। त्रैलोक्यनिधये पतये त्रैलोक्यनिधये श्रीमहाविष्णुस्वरूप श्रीधन्वन्तरी स्वरूप श्री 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 औषधचक्रनारायणाय स्वाहा। निधये महाविष्णुस्वरूप धन्वन्तरी स्वरूप नारायणाय स्वाहा। नारायण स्वाहा। पूरा श्लोक अच्छी तरह से सुनकर अच्छी तरह से दोहराना। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। त्रैलोक्यपतये त्रैलोक्यनिधये श्रीमहाविष्णुस्वरूप श्रीधन्वन्तरी स्वरूप श्री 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 औषधचक्रनारायणाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय स्वरूप श्री श्री नारायणाय स्वाहा। वन मोर टाइम अच्छी तरह से सुनकर दोहरा। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय। त्रैलोक्यपतये त्रैलोक्यनिधये श्रीमहाविष्णुस्वरूप श्रीधन्वन्तरी स्वरूप श्री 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 औषधचक्रनारायणाय स्वाहा। ॐ नमो भगवते महासुदर्शनाय वासुदेवाय। सर्वनाशाय सर्वरोगनिवारणाय त्रैलोक्यनिवारणाय त्रैलोक्ये महाविष्णुस्वरूपी श्री श्री औषध नारायणाय स्वाहा। Now for recording purpose एक बार मैं बोलूंगा, आपको सिर्फ श्रवण करना है, कुछ डाउट है तो नोट करके रखना। ओम नमो भगवते महासुदर्शनाय वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वभयविनाशाय सर्वरोगनिवारणाय त्रैलोक्यपथये त्रैलोक्यनिधये श्रीमहाविष्णुस्वरूप श्रीधन्वन्तरी स्वरूप श्री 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 औषधचक्रनारायणाय स्वाहा। Now repeat after. Hare Krishna Hare Krishna Hare Krishna Hare Krishna Krishna Hare Hare Krishna Hare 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 Rama Hare Rama Hare Rama Hare Rama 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 Hare Hare Rama Rama Hare Hare.